नित्यपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं चिकातु भेषजम् शं नो अस्तु द्विपदे शं चतुष्पदे ॐ शान्ति शान्ति शान्तिः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद् स भूमिम् विश्वतो वृत्त्वा अत्यतिष्ठत् दशाङ्गुलम् पुरुष एवेदगुम् सर्वम् यद्भूतम् यच्छपव्यम् उदामृतत्वस्येषा नः यदन्नेनातिरोहति एतावानस्य महिमा अतो जायाकुश्च पूरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतम् दिवि त्रिपादूर्वौ दैत्पुरुषः पादोऽस्येहाभवात्मुनः ततो विश्वम् व्यक्रामत् शासनानशने अभि तस्मात् विराट जायत विराजोऽधि पूरुषः स जातो अत्यरिच्यत कश्चाद्भूमिमतो पुरः यत्पुरुषेण हविषाः देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म हिम शरद्दभिः सप्तास्यासन् परिदयः त्रिसप्तः समिदः कृताः देवा यद्यज्ञम् तन्वानाः अवर्धन् पुरुषम् पशुम् तम् यज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवायजन्त साध्या ऋषयश्च ये तस्मात् यज्ञात् सर्वभूतः सम्प्रतम् पृषदाज्यम् पशुगुस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्मात् यज्ञात् सर्वभूतः नृजः सामानि जग्भिरे छन्दागुंसि जग्भिरे तस्य